मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादनतत्परां मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं
तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम् मातङ्गीं श्यामलां देवीं वीणावादन तत्परा मातङ्गीं भजते भक्तः सर्वज्ञत्वं लभेत् ध्रुवम्